अथ नानशून्यस्थलम् परापरसमापेक्षा परापरसमापेक्षा भावाभावविवेचनम् भावाभावविवेचनम् <bhāva>, ब्रह्मणि तन्नास्ति ज्ञानम् ब्रह्मणि तन्नास्ति ज्ञानशून्यस्थलं विदुः ज्ञानशून्यस्थलं विदुः विदु। जले जलमिवन्यस्तम् जले जलमिवन्यस्तम् वह्नौ वन्हिरिवार्पितम् वह्नौ वन्हिरिवार्पितम् परे ब्रह्मणि लीनात्मा परे ब्रह्मणि लीनात्मा विभागेन न दृश्यते विभागेन न दृश्यते सर्वात्मनि परे तत्त्वे सर्वात्मनि परे तत्त्वे भेदशङ्का विवर्जिते भेदशङ्का विवर्जिते नात्रादिव्यवहारोत्तम् ज्ञात्रादिव्यवहारोत्तम् कुतो ज्ञानं विभाव्यते कूतो भाव्यते निरा निर्विकार निराकारम् निर्विकारम् निराकारम् नित्यम् सीमा विवर्जितम् नित्यम् सीमा ितम् व्योमवत् परमम् ब्रह्मा व्योमवत् परमम् ब्रह्मा निर्विकल्पतया स्थितम् निर्विकल्पतया स्थितम् न पृथिव्यादीनि भूतानि न पृथ्व्यादीनि भूतानि न ग्रहा नैव तारकाः न ग्रहाणैव तारकाः न देवा न मनुष्याश्च न देवा न मनुष्याश्च न तिर्यञ्चो न चापरे परे नतिर्यो न चा तस्मिन् केवलचिन् मात्रा तस्मिन् केवलचिन्मात्रा सतानन्दैकलक्षणे सत् नन्द्रैकलक्षणे त्वन्ताहन्तादि संरुढम् त्वन्ताहन्तादि संरुढम् विज्ञानम् केन भाव्यते विज्ञानम् केन भाव्यते नेयाभावाद्विशेषेण नेयाभावाद्विषे शून्यकल्पं विभाव्यते शून्यकल्पं विभाव्यते दातृघ्नेयादिभिः शून्यम् ज्ञातृज्ञेयादिभिः शून्यम् शून्यम् ज्ञानादिभिर्गुणैः शून्यम् ज्ञानादिभिर्गुणैः आदावन्ते च मध्ये च आदावन्ते च मध्ये चू सर्वत्र सर्वदा शून्यं सर्वत्र द्विती सर्वदा द्वितीयेन पदार्थेन द्वितीयेन पदार्थेन शून्यं शून्यं विभाव्यते शून्यं शून्यं विभाव्यते केवलं सच्चिदानन्द केवलं सच्चिदानन्द प्रकाशाद्वयलक्षणम् प्रकाशाद्वयलक्षणम् शून्यकल्पं पराकाशम् शून्यकल्पं पराकाशम् परब्रह्म प्रकाशते परब्रह्म प्रकाशते शून्यज्ञानादि शून्यज्ञानादिसङ्कल्पे सर्वार्थसाधने शून्य सर्वार्थसाधने ज्योतिर्लिङ्गे चिदाकारे ज्योतिर्लिङ्गे चिदाकारे स्वप्रकाशे निरुत्तरे स्वप्रकाशे निरुत्तरे केकी भावमुपेतस्य एकी भावमुपेतस्य कथम् ज्ञानस्य सम्भवः कथम् ज्ञानस्य सम्भवः यस्य कार्यदशा नास्ति यस्य कार्यदशा नास्ति कारणत्वमथापि वा कारणत्वमथापि वा शेषत्वम् नैव शेषित्वम् शेषत्वम् नैव शेषित्वम् समु पर उच्यते समुक्तः पर उच्यते इति ज्ञानशून्यस्थलम् शास्त्रोपसंहारः शिवैक्यस्थलम् एतावदुक्त्वा परम प्रबोधम् एतावदुक्त्वा परम प्रबोधम् अद्वैतमानन्द शिव अद्वैतमानन्द शिव देव्यै पुरा भाषितमीश्वरेण देव्यै पुरा भाषितमीश्वरेण तूष्णीमभूद्यानपरो गणेन्द्रः तूष्णी मूद्यानपरो गणेन्द्रः